दीपज्वलनार्थं जयन्तिलाल महोदयं सपत्नीं च आह्वयामि। धन्यवादः महोदय, धन्यवादः महोदय। इदानीं प्रार्थना श्लोकान् वक्तुं नेपर्विल् BK2 किड्स् आह्वयामि, बालकान् आह्वयामि। गुरुर्ब्रह्मा गुरुर्विष्णु गुरुर्देवो महेश्वर गुरु साक्षात् परब्रह्म तस्मै श्री गुरवे नमः। पठामि संस्कृतं नित्यं वदामि संस्कृतं सदा ध्यायामि संस्कृतं सम्यक् वन्दे संस्कृतमातरम्। संस्कृतस्य प्रसाराय नैजं सर्वं ददाम्यहं। संस्कृतस्य सदा भक्तो वन्दे संस्कृतमातरम्। संस्कृतस्य कृते जीवं संस्कृतस्य कृते यदन् आत्मानं माहुतं मन्ये वन्दे संस्कृतमातरम्। हिन्दुधर्म समाजं च पवित्रं सन्निधिं तथा संरक्ष्य अनुकूलयामः विश्वं शान्ति समन्वितम्। धन्यवादः। शिबिरगीतं गायितुं श्री गोपाल महोदय आह्वयामि। नित्यमविरतं चलनीयम् नैजं कार्यं करणीयम् नित्यमविरतं चलनीयम् नैजं कार्यं करणीयम् गगने यान्ति च तारकयूथः चन्द्रभास्करावविरामम्। घूर्णति पृथिवी नित्यं स्वाक्षे भवतु दिनं रजनीकामम्। गगने यान्ति च तारकयूथः चन्द्रभास्करावविरामम्। घूर्णति पृथिवी नित्यं स्वाक्षे भवतु दिनं रजनीकामम्। पवनः प्रवहति मन्दं सुखदः कार्ये तथैव रमणीयम्। नैजं कार्यं करणीयम् नैजं कार्यं करणीयम् नित्यमविरतं चलनीयम् नैजं कार्यं करणीयम् नित्यं कार्यं कुर्वन् कूर्मो निजलक्ष्यं प्राप्नोति वरम्। अलसः शशक सबलः सन्नपि लक्ष्यात् दूरं भवति परम्। नित्यं कार्यं कुर्वन् कूर्मो निजलक्ष्यं प्राप्नोति वरम्।
नित्यं कार्यं कुर्वन् कुर्वो निजलक्ष्यं प्राप्नोति वरम् अलसः शशक सबलः सन्नपि लक्ष्यात् दूरं भवति परम् अलसः शशकः सबलः सन्नपि लक्ष्यात् दूरं भवति परम् आलस्यं त्यज संकल्पं कुरु साफल्यं संवरणीयम् आलस्यं त्यज संकल्पं कुरु साफल्यं संवरणीयम् नैजं कार्यं करणीयम् नैजं कार्यं करणीयम् नित्यमविरतं चलनीयम् नित्यमविरतं चलनीयम् नैजं कार्यं करणीयम् नैजं कार्यं करणीयम् सागरवक्षसि धुनोति नावं झञ्झावातो हा कष्टम् सागरवक्षसि धुनोति नावं झञ्झावातो हा कष्टम् त्यजति साहसं नैव धीवरो वृणोति विजयं प्राप्य तटम् त्यजति साहसं नैव धीवरो वृणोति विजयं प्राप्य तटम् सागरवक्षसि धुनोति नावं झञ्झावातो हा कष्टम् सागरवक्षसि धुनोति नावं झञ्झावातो हा कष्टम् त्यजति साहसं नैव धीवरो वृणोति विजयं प्राप्य तटम् त्यजति साहसं नैव धीवरो वृणोति विजयं प्राप्य तटम् दौर्बल्यं त्यज धैर्यं धृत्वा विपत्सागरे तरणीयम् दौर्बल्यं त्यज धैर्यं धृत्वा विपत्सागरे तरणीयम् नैजं कार्यं करणीयम् नैजं कार्यं करणीयम् नित्यमविरतं चलनीयम् नित्यमविरतं चलनीयम् नैजं कार्यं करणीयम् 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 धन्यवादः धन्यवादः महोदय। अद्य 27तम शताधिक पंचसहस्रोत्तर युगाब्दः 5127 कलियुगाब्दः इत्युक्ते महाभारतस्य अनन्तरं यदा कृष्णस्य समाप्तिः जाता तदा कलियुगः आरब्धः इत्युक्ते 5127 इयर्स् अनन्तरम् इदानीं कलियुगः इति अस्माकं श्रद्धा। अपि च 60 इयर्स् सैकल् भवति अस्माकम्। अतः विश्वावसु नाम संवत्सरे इदानीं वसन्त ऋतुः, भवन्तः सर्वे जानन्ति एव वसन्त ऋतुः, वैशाखमासे इदानीं कृष्णपक्षे डार्क् हाफ् आफ् द मून्, कृष्णपक्षे षष्ठीदिनाङ्कः इत्युक्ते 6th डे आफ् द कृष्णपक्ष इत्यर्थः। So this is how we keep track. अस्माकं तु भवति लूनी सोलार् कैलेण्डर्, बोत् मून् एण्ड् सन्। इदानीं सूक्तिः वक्तव्यम्। एतत् भाष्ये, संस्कृतभाष्ये एतदस्ति, दुर्लभं त्रयमेव एतत् दैवानुग्रह हेतुकं मनुष्यत्वं मुमुक्षत्वं महापुरुष संश्रयः इति। अर्थः किम् इत्युक्ते अस्माकं जीवने त्रीणि वस्तूनि सन्ति। दुर्लभं, वेरी डिफिकल्ट् टु गेट्। किं? मनुष्यत्वं, ह्यूमन् फार्म्, मनुष्यत्वं कठिनं। मुमुक्षत्वं, तीव्रा इच्छा फॉर मोक्ष,
मोक्षं प्राप्तुं तीव्राय च मुमुक्षत्वम् इति महापुरुष संश्रयः महापुरुषैः सह गुड ग्रेट पीपल तैः सह संश्रयः आश्रयः कठिनम् इति सो दो ऑल दीज आर वेरी डिफिकल्ट इति सूक्तिः संस्कृत भारत्या द्वारा वयं ज्ञातुं शक्नुमः महापुरुषैः सह सम्भाषणं वा संस्कृतेन सम्भाषणं तैः सह मेलनमपि कर्तुं शक्नुमः अतः निश्चयेन वयं सर्वे अत्र आगताः धन्यवादः इदानीं लघु अय्यर् सुभाषितं वक्तुम् आह्वयामि नमस्ते मम नाम लक्ष्मीनारायणः अहं नेपर्विल् केन्द्रस्य छात्रः अस्मि L2 वर्गे पठामि अद्य अहम् एकं सुभाषितं वदामि सुभाषितं परोपकाराय फलन्ति वृक्षाः परोपकाराय वहन्ति नद्यः परोपकाराय दुहन्ति गावः परोपकारार्थम् इदं शरीरम् अर्थात् लोके वृक्षस्य फलानि नदीनां प्रवाहः धेनूनां क्षीरदोहनं फलार्थं भवति इदं मनुष्यशरीरमपि परोपकारार्थं भवतु इति चिन्तयामः इदानीम् अहं पुनः वदामि परोपकाराय अहं वदामि सर्वे अनुवदन्तु परोपकाराय फलन्ति वृक्षाः परोपकाराय वहन्ति नद्यः परोपकाराय दुहन्ति गावः परोपकारार्थम् इदं शरीरम् नमस्ते बहु सम्यक् सुभाषितं महोदय धन्यवादः स्वागतं कर्तुं संगीता महोदयां प्रार्थयामि नमस्ते मम नाम संगीता कार्यक्रमाय सर्वेषां स्वागतं कार्यक्रमस्य अध्यक्षः लक्ष्मीनारायण महिशेखर महोदय स्वागतं विशिष्टातिथिः HSS कार्यकर्ता संजय जी पटेल वर्याय स्वागतं व्याहरामि छात्राः मातापितरौ कुटुम्बजनाः मित्राणि सर्वेभ्यः स्वागतं धन्यवादः अध्यक्ष परिचयः कर्तुं कल्याण महोदयम् आह्वयामि सर्वेषां कृते मम नमस्कारः अत्र अध्यक्ष महोदय लक्ष्मीनारायण महोदय अस्ति इदानीम् अहम् एकं संक्षिप्तं परिचय तस्य कारयामि लक्ष्मीनारायण महोदय अत्र शिकागो क्षेत्रीय ये सन्ति संस्कृत कार्यकर्तारः सर्वेषां कृते ज्येष्ठः वरिष्ठः मार्गदर्शकः अस्ति तस्य स्वर्गीय पत्नी उषा महिशेखर महोदया अत्र अस्मिन् क्षेत्रे संस्कृतकार्यम् आरब्धवती अस्माकं सर्वे तस्याः कृतज्ञाः
स्मः। वयं सर्वे कृतज्ञाः स्मः। महोदय अपि बहुवर्षेभ्यः प्रतिवर्षं संस्कृतकार्यस्य कृते अत्र समर्थनं ददाति, प्रोत्साहनं ददाति। अन्यपि तस्य अतीव महत्वपूर्ण योगदानम् अपि अस्ति। अत्र संस्कृतभारत्यैः योगदानं सः प्रतिवर्षं ददाति। सो मम तत्र तस्य कृते धन्यवादः अस्ति। अपि वयं सर्वे कृतज्ञाः स्मः। धन्यवाद कल्याण महोदय। यह वर्षे काजल महोदय संचालिका रूपेण कार्यक्रम करोति। एषा महती जिम्मेदारी अस्ति। सः बहु सम्यक् रूपेण कार्यं करोति। तथा बहु धन्यवादः। एतस्मिन् वार्षिक उत्सवे सम्मिलित्वा मम महत् आनन्दः जातः। अहम् एषः अवसरः स्वीकर्तुम् इच्छामि। सर्वेषां योगदानस्य च सहकार्यस्य प्रशंसा कर्तुम् इच्छामि। यथा सर्वे जानाति, त्रयदिनात्मक गंगोत्री शिबिरे अत्यंत सफलं जातम्। न केवलं वयम् अधिकं संस्कृतम् अपठामः, अपि तु वयं बहु मनोरञ्जनं हास्यं च प्राप्तवन्तः। कस्यापि संस्थायाः विकासाय अधिकं श्रमः आवश्यकम् अस्ति। यह वयं सर्वे जानाति। पुनरपि धन्यवादः। यह मम विचारेण यूयं सह सहकार्येण वयं सर्वे वर्धमाः। पुनः एकवारं धन्यवादः। अहं ChatGPT अपि धन्यवादः करोमि। सम्यक् महोदय, धन्यवादः। इदानीं नेपर्गल् बालवर्गस्य रूपकं पश्यामः। नमस्ते। वयं नेपालगल् छात्राः एकं रूपकं प्रदर्शयामः। यथा सर्वे जानन्ति, भगवतः गणेशस्य ज्ञानशक्तिः। शिवपार्वत्योः बुद्धिपरीक्षणे विजयं प्राप्य ज्ञानस्य फलं प्राप्तवान् इति। एषा कथा इदानीन्तनकाले प्रवर्तते चेत् कथं भवति इति इदानीम् अस्माकं रूपके पश्यामः। माउंट कैलाश 2.0 प्रतिरूपं शिवः तस्य वायर्लेस् इयर्बड् कर्णे स्थापयित्वा ध्यानं करोति। पार्वती तु ऑनलाइन ज़ुम्बा कक्षायां मग्ना अस्ति। दूरवाण्यां रील्स् कुर्वान् अस्ति गणेशस्य। वर्चुवल् रियालिटी क्रीडायां व्यापृतः कार्तिकेयः। शिवस्य सर्वे जनाः स्वस्थकार्येषु व्यस्तताः सन्ति। सर्वं स्वस्थं भवति तदा कलप्रियः नारदमुनिः तत्र आगतः। नारायण नारायण अहो नारायण नारायण अहो क्षम्यताम्। ओम नमः शिवाय। ओम नमः शिवाय। हे नारद, किं कारणेन आगतवान्? अन्यत् किं? वयम् अत्र शान्त्या वसामः इति सः अनुभूतवान्। अतः अस्मान् पीडयितुम् एव सः आगतवान्।
देवा किमर्थं निष्कलङ्कं मा उपहसति दृश्यताम् ज्ञानफलम् आनीतवान् जैवफलम् एतत् GMO मुक्तम् अपि च प्रज्ञा 5G वेगं च निषिद्धम् अस्ति। सः किमपि कर्तुम् एव आगतम्। नास्ति नास्ति कुटुम्बकल्याणाय इदं फलम् आनीतम्। सत्यं वदतु नारदा। क्षम्यतां देवी, इदं फलं बालकाभ्याम् अस्ति, परन्तु विभज्यं मा खादतु, सम्पूर्णं खादनीयम्। जानामि, बालकाभ्यां कलहः कारयितुम् आगतः। भवतः हितार्थी अस्मि देव। पार्वती स्वकार्ये मग्नो बालकौ आह्वयति। गणेश, कार्तिकेय अत्र आगच्छतम्। किम् अम्ब? शीघ्रं वद, अहं क्रीडामध्ये अस्मि। पश्यतामत्र नारदमुनिः एकं ज्ञानफलम् आनीतवान् अस्ति, किन्तु तत्फलम् एकः एव सम्पूर्णं खादेत्। अतः अस्मान् बुद्धिपरीक्षार्थम् एकां क्रीडां कर्तुमिच्छामि। यः क्रीडायाम् उत्तीर्णः भवति सः ज्ञानफलं प्राप्स्यति। चिन्तयतु, हे लक्ष्मी, लोकः इति किम्? यस्य कुटुम्बः स्नेहविवेकपूर्णं स्थानम् अपि च पृथ्वी। कृपया वक्तं वदतु। उत्तमं, पर्याप्तम्। भवान् किं कृतम् इदानीं? त्वं लघुपञ्चकः, भवान् चतुरः। कार्तिकेयः वेगेन कैलासं प्रत्यागच्छति। सः पश्यति भ्राता गणेशः आनन्देन ज्ञानफलं खादति इति। कार्तिकेयः कुपितः, सः रोषेण मातापितरौ प्रति गच्छति। भवतः सर्वे मां वञ्चन्ति। अहं परिश्रमं कृतवान्, तथापि सः एव फलं प्राप्तवान्। पाटवेन कार्यं करणीयं, न तु श्रमेण। चिन्तयित्वा एव कार्यं करणीयं, न त्वरया। भवद्भिः सह अहं कदापि न वसामि। भवन्तः सर्वे वञ्चकाः। कार्तिकेय मा गच्छतु। कार्तिकेयः पलनिगिरिम् आगच्छत्। सः वृक्षस्य अधः दुःखेन उपविशति। तदा तत्र एकं ज्येष्ठमातरं मिलति। भवान् माता पितृभ्यां मा कुपितु। मात्रे स्थगतु, तेषां कार्यं मा वदतु। पश्यतु, भवान् एकेन किं करोति अत्र? भवतः हस्ते दूरवाणी अपि नास्ति,
कथमत्र जीवति? आम् आम् मातरं पितरं विना जीवितुं शक्नोमि, परन्तु दूरवाणीं विना जीवितुं नास्ति एव। चिन्ता मास्तु, गत्वा मातरं पितरं क्षमा याचतु, तो भवन्तः क्षमेत, नूतनदूरवाणी अपि लभते। धन्यवादः मात्रे, भवती मम रक्षिका। कार्तिकेयः कैलासं प्रत्यागतवान्, कुटुम्बेन सह पुनः समागमं कृतवान्। मम नाम अनन्या। मम नाम तुषारा। मम नाम श्रीवैष्णवी। मम नाम श्रीहर्ष। मम नाम हिंसी। मम नाम अनीशः। मम नाम निधि। बहु सम्यक् रूपकम्। इदानीं शाम्बर् बालवर्गस्य रूपकं पश्यामः। अद्य वयं दिनेशः विक्रमः च मिलामः। दिनेशः गर्दभः, विक्रमः जम्बूकः। कस्मिंश्चित् दिने किम् अभवत् पश्यामः। विक्रम पश्यतु, अतः परम् अहं स्वर्णगर्भः नास्मि, इदानीम् अहं व्याघ्रः। आम् हिनेश, भवान् अतीव भयानकः दृश्यते। अहो, एतत् तव उच्चं वा? मां न अपसहतु, अतः परं जनः मम नश्यति। मया बलं न वहीं, केवलं तुरुं न करणीयम्। अहो देवा, व्याघ्रः अस्ति, दमन्तु। अस्तु अस्तु, परन्तु स्मरतु, यदि भवान् गर्दभः इव व्यवहरति, तर्हि भवन्तं प्रति तादृशम् एव व्यवहरन्ति। असम्भवं मित्र, अहं सत्येन व्याघ्रः अस्मि। सः व्याघ्रः नास्ति भो, स तु दिनेशः गर्दभः एव। पश्यतु दिनेशः, केवलं वेषं धरित्वा भवान् व्याघ्रः न भविष्यति। व्याघ्रः इव व्यवहारम् अपि कर्तुम् आवश्यकम्। अस्माभिः दुर्बुद्धिः त्यक्तव्या, सद्गुणान् प्राप्तव्याः। अस्माकं परिवर्तनम् आवश्यकं, परन्तु सीमां ज्ञात्वा तस्यां स्थातव्यं च। धन्यवादः। धन्यवादः। बहु उत्तमरूपकम्।